श्री महात्रिपुरसुन्दरी षट्कम् मनोज्ञमणिकुण्डलां महितचक्रराजलयां मनोऽम्बुजविहारिणीं परशिवस्य वामाङ्कगां महाहरिमुखामरप्रणतपादपङ्केरुहां महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् मतङ्गमुनिपूजितां मथितपापसङ्घां जवान्मदारुणीतलोचनां मदमुखारिनिर्वापिणीं मनःसुयामिनां सदा स्थितिविहारिणीं मेदतो महात्रिपुरसुन्दरीं मनसि भावयो सन्ततम् विचित्रकविताप्रदां न ततर्तेर्विलम्बं विना विधीन्द्रहरिवन्दितां विधिनिषेधसक्तार्चितां विनायकविभावसूद्भवविभासि पार्श्वद्वयां महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विनिन्दतविभावरी विटसहस्रगर्वाननां विनिर्मितजगत्त्रयीं विधुसमानमन्दस्मितां विबोधनपटीयसीं विनतसन्ततेः सत्वरं महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विमानचरमानिनी विहितपादसेवां मुदा विशालनयनाम्बुजां विधृतचापपाशाङ्कुशां विशुद्धिसरसीरुहे कृतनिजासनां सर्वदा महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् विरागिजनसेवितां विमलबुद्धिसन्दायिनीं विराधरिपुपूजितां विविधरत्नभूषोज्ज्वलां विरञ्चिहरिसुन्दरी कलितचामरावीजनां महात्रिपुरसुन्दरीं मनसि भावये सन्ततम् इति शृङ्गेरी श्री जगद्गुरु श्री सच्चिदानन्द शिवाभिनव नृसिंह भारती स्वामिभिः विरचितं श्री महात्रिपुरसुन्दरी षट्कम्।